सर्व भक्तमंडळींना सप्रेम नमस्कार. आज संकष्टी चतुर्थी, त्यामुळं आपण अभिषेक बघायला जमलेलो आहोत. आज जायच्या आधी तुम्हाला काही फोटो दाखवतो, बघा. हे अयोध्येचे रामलला, ही रचीला लाईट लाव की. हे अयोध्येचे रामलला. इकडं हिऱ्याने सजवलेले गणपती आहेत आणि इकडच्या बाजूला व्यंकटेश्वर आहे. पलीकडच्या बाजूला तुम्हाला महाविष्णू दिसतील. शंख चक्र गदा घेऊन ते उभारले आहेत. हे आता नवीनच सुधारणा झालेली आहे. आता आपण आज जाऊन अभिषेक भरू. हे गणपतीचा अभिषेक सुरू आहे. हे देखे कागद देखे तो ही यादी, याच्यामध्ये तुमच्या सगळ्यांची नावं आहेत आणि त्याच्या पुढं तुमचे सगळे गोत्र आहेत. ही यादीप्रमाणे नावं घेऊन गणपतीचा संकल्प सोडला जातो व तुमच्यासाठी अभिषेक केला जातो. सरकडे इकडे सुरू करा. ओम भद्रं कर्णे विशुण्याम देवाः भद्रं पश्येम स्थिरैरङ्गैः सुष्ठुमांशस्तनुभिर्क्षेम देवहितं यदायुः. स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति न साक्षो अरिष्ठनेमहि स्वस्ति नो बृहस्पतिर्दधातु. हरि ओम नमस्ते गणपतये. त्वमेव प्रत्यक्षं तत्त्वमसि, त्वमेव केवलं कर्तासि, त्वमेव केवलं धर्तासि, त्वमेव सर्वं खल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि. भवत्वं माम् अववक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुषाम् अवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचूर्ध्वात् अवाधरात् सर्वतो मां पाहि पाहि समन्तात्. त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि. त्वं प्रत्यक्षं ब्रह्मासि. त्वं ज्ञानमयो विज्ञानमयोऽसि. सर्वं जगदिदं त्वत्पूजायते. सर्वं जगदिदं त्वत्तिष्ठते. सर्वं जगदिदं त्वयैवेशति. सर्वं जगदिदं त्वयि प्रत्येति. त्वं भूमिरापो नरो निलो नभः. त्वं चत्वारि वाक्पदानि. त्वं गुणत्रयातीतः. त्वं देहत्रयातीतः. त्वं कालत्रयातीतः. त्वं मूलाधारसितोषि नित्यं. त्वं शक्तित्रयात्मकः. त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमः. त्वं ब्रह्म भूर्भुवस्वरो गणादीन् पूर्वोच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतः अर्धेन्दुरचितं तारेण रुद्धम्. एतत्त्वमनुस्वरूपं जगादपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तिरूपं बिन्दुत्तररूपं. नादसंघानं सहिताः सन्धिः सैष्या गणेश विद्या गणक ऋषिः निःश्रुत गायत्री छन्दः गणपतिर्देवता. ॐ गणपतये नमः. एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्. हे
एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारणं हृदञ्जवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारुणार्चितम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्मनम् एवं ध्यायति यो नित्यं स योगी योगिनां मनः। नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। हरि ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अवक्तारम् अवशोतारम् अवदातारम् अवधातारम् अवानुचां नवशिष्टम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचूर्ध्वातात् अवाधरातात् सर्वतो मां पाहि पाहि त्वं मान्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दात्मज्योतिरोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं सर्वं जगदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयैमेषति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नरो निरूनवः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारशिरोषि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रः त्वं इन्द्रः त्वं अग्निः त्वं वायुः त्वं सूर्यः त्वं चन्द्रमः त्वं ब्रह्मभूर्भुवस्वरूप गणादीन् पूर्वमुच्चार्य वर्णादीन् तदनन्तरम् अनुस्वार परतरः हरधेर्युजितं तारेण रुद्धम् एकत्वमनुस्वरूपम् ऋकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारः शान्तिरूपम् वेन्दूत्तररूपम् नादसंहानम् सहिता सन्धिः सैषा गणेश विद्या गणकऋषि निश्रित गायत्री छन्दः गणपतिर्देवता ओम गणपते नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमाङ्कुशधारणं हृदञ्जवरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैर्पूजितं भक्तानुकम्पिनं देवं जगत्कारण अच्युतम् आविर्भूतं च सृष्ट्यादौ प्रकृते पुरुषात्मनम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते लम्बोदराय एकदन्ताय विघ्ननाशने शिवसुताय श्रीवरदमूर्तये नमः। मंडळी, इथं अभिषेक समाप्त झाला आहे. आपण परत आरतीच्या वेळेला भेटूया. नमस्कार.